चतुष्षष्ट्या तन्त्रैः सकलमधिसन्धाय भुवनं सिद्धिदर्शितिः प्रसवपरतन्त्रैर्पशुपति पुनस्त्वन्निर्बन्धान् अखिलपुरुषादैकघटना स्वतन्त्रं ते तन्त्रं शिथितलमवादीत अदितम्। शिवशक्तिः काम शिथिरधरवे शीतकिरण स्मरोऽहं चक्रः तदनु च परामारहरयः अमीरिल्लेकाभिस्तिसृभिः अवसानेषु गणिताः भजन्ते वर्णास्ते तव जननि नाम वयवताम्। स्मरं योनिं लक्ष्मी हृदयमिदमाधौ तव मनो निधायैके नित्येः निरवधि महाभोग रसिका भजन्ते त्वां चिन्ताः मणिगुणनिबद्धाक्षवलया शिवाग्नौ जिह्वन्तः सुरभिकृततार उदिशतै। शरीरं त्वं शम्भो शशिमिहिरवक्षोरुहयुगं तवात्मानं मन्ये भगवति नवात्मानमनकम् अधकशेषकशेषीत्यम् उभयसाधारणतया सिद्धसम्पन्दो वां समरसपरानन्दपरयो। मनस्त्वं व्योमत्वं मरुदसि मरुत्सारतिरसि त्वमापस्त्वं भूमिः त्वयि परिणतायां न हि परं त्वमेव स्वात्मानं परिणमयितुं विश्ववपुषा चिदानन्दाकारं शिवयुवतिभावेन बिभृशे। तवाज्ञाचक्रस्थं तपनशशिकोटिद्युदितरं परं शम्भुं वन्दे परिमिलितपार्श्वं परचिता यमाराध्यन् भक्त्या रविशशिसुसेना अविषये निरालोके लोके निवसति हि बालोक भुवने। विशुद्धौ देशुद्धां स्फटिकविशतं व्योमजनकं शिवं सेवे देवीमपि शिवसमान व्यवसितां ययो कान्त्या यान्त्या शशिकिरणसारोप्य शरणे विदुधान्तर्वान्ता विलसति चकोरीव जगति। समुन्मीलसंवेद कमलमकरन्दैकरसिकं भजेऽहं सत्त्वं त्वं किमपि महतां मानसचरं यदा लाभादष्टादशगुणितविद्या परिणतिः यदा धत्ते दोषात् गुणमखिलमद्यभ्य भय इव। तव स्वादिष्टानि कुतवहमधिष्ठाय निरतं तमीडे संवर्तं जननि महतीं तां सचमयां यदा लोके लोकान् दहति महसि क्रोधकलिते दयार्द्राया दृष्टिः शिशिरमुपचारं रचयति। दडित्वं संसक्त्या तिमिरपरिपन्थी स्फुरणया स्फुरन्नानारत्नाभरण परिणतेन्द्र तनुषं धवश्यामं मेघं कमपि मणिपूरैकशरणं निषेवे वर्षन्तं हरमिहिरदत्तं त्रिभुवनम्। तवाधारे मूले। सहसमयया लास्यपरया नवात्मानं मन्ये नवरसमहाताण्डवनटम् उभाभ्यां मेधाभ्याम् उदयविधिमुक्तिश्च दयया क्षणादाभ्यां जग्ने जनकजननी मज्जगदितम्. நைவேத்தியம் காண்பித்து தீபாராதனை செய்ய வேண்டும்.